ॐ नमः संभवाय च मयो भवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च भगवते श्री सां सदाशिवाय नमः। शुद्धोदकस्नानं समर्पयामि। ॐ पयः पृथिव्यां पय ओखधिगो पयो दिव्यन्तरिक्षे पयोधाः पायसवतीः प्रदिशाः सन्तु मह्यं। भगवते श्री सां सदाशिवाय नमः। पयः स्नानं समर्पयामि। पयः स्नानान्ते शुद्धोदकस्नानं जलं समर्पयामि। ॐ दादिक्रावणो आकारिकं जिष्णोरस्य वाजिनः सुरभिनो मुखाकर्तृण आयुगुं गीतारिगत। भगवते श्री सां सदाशिवाय नमः। दधिस्नानं समर्पयामि। दधिस्नानान्ते शुद्धोदकस्नानं जलं ॐ शुद्धवालः सर्वशुद्धवालो मणिवालस्तदास्मिनः श्वेतः श्वेताक्षो रुणस्ते रुद्राय वसुपतये कर्णः रामावलिप्ता रौद्रा नभो रूपा पार्जन्याः। ॐ घृतं मिमिक्षे घृतमस्य यो निर्घृते सुतो घृतं स्वधाम्मा अनुपदमा वाहवादय स्वाहा घृतं मृकवक्षिहव्यं। भगवते श्री सां सदाशिवाय नमः। घृतस्नानं समर्पयामि। घृतस्नानान्ते शुद्धोदकस्नानं जलं समर्पयामि। ॐ मधुपातारिताय ते मधुक्षरन्ति सिन्धवः मद्वीनाः सन्तोषधीः मधुनक्तमुतो रसो मधुमदवार्धिवगुं व्रजः मधुदेवरस्तु नः पिता मधुमाण्डो वनस्पतिर्मधुमा अस्तु सूर्यः मद्भिर्गावो भवन्तु नः। भगवते श्री सां सदाशिवाय नमः। मधुस्नानं समर्पयामि। मधुस्नानान्ते शुद्धोदकस्नानं जलं समर्पयामि।